नमो नमः, नमो नमः। नमो नमः गुरुवर्य। स्वागतम्, अभिनंदनम्। पल्लवी आगता। नमो नमः नमो सर्वेभ्यो। नमो नमः, नमो नमः। सुप्रभातम्, स्वागतम्, अभिनंदनम्। सुप्रभातम्। सुप्रभातम्। पल्लवी आगतवती। शोभनम्। पल्लवी आगता। नमो नमः महोदय जी। नमो नमः महोदय जी। नमो नमः। गायत्री आगतवती। अस्तु। नमो नमः गुरुमा। नमो नमः गुरु। नमो नमः। विभूति महोदय आगतवान् वा? तत्र जनककल्पस्य नाम्ना एव प्रायशः अस्ति। सुजिता महोदय नमो नमः। ममता भगिनी नमो नमः। नमो नमः माम। नमो नमः। नमो नमः। नमो नमः महोदय। नमो नमो महोदय। नमो नमः। नमो नमः। नमो नमः महोदय। नमो नमः। गतिकृष्ण महोदयः आगतवान्। अस्तु। कादम्बिनी आगतवती। नमो अस्तु। नमः सागरिका भगिनी। नमो नमः। नमो नमः नमो महोदय। नमः सब। नमो नमः। सुनीता आगतवती। तृप्तिमयी महोदया अपि आगतवती। अस्तु।
अस्तु, प्रायशः सर्वेपि समागताः भवतु नाम। इदानीं प्रारम्भं कुर्मः। वक्रतुण्ड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सर्वेभ्यो नमो नमः। सुप्रभातम्। अहमस्मि अत्र सञ्चालिकारूपेण भवतां समक्षम् असमप्रान्ततः डॉक्टर सागरिका भट्टाचार्य। लोकभाषा प्रचार समितेः रविवासरीय स्नेहमिलन कार्यक्रमं प्रति एकतन्त्रेण भवतां सर्वेषाम् अहं स्वागतं करोमि। तथापि अस्माकं परम्परा विद्यते, स्वागतपरम्परा। तदर्थम् अहं वैयक्तिकरूपेण अत्र प्रमुखानां स्वागतं कर्तुम् इच्छामि। सर्वादौ अहं स्वागतं करोमि अस्माकं समितेः ये भवन्ति जनककल्पाः मान्याः डॉक्टर सदानंद दीक्षित महाभागाः वटवृक्षरूपेण अस्माकं मध्ये एव निवसन्ति। तेषां महाभागानां छत्रछायायामेव वयम् अत्र कार्यरताः भवामः। अतः महाभागानां कृतेपि हार्दिकं स्वागतं प्रणामं च व्यहरामि। ततः परं स्वागतं कर्तुम् इच्छामि अस्माकं कार्यक्रमस्य अध्यक्षपादाः याः भवन्ति मान्याः प्रोफेसर रुणिमा शर्मा महाभागाः। तासां महाभागानां कृतेपि हार्दिकं स्वागतं प्रणामं च व्यहरामि। इतः परं स्वागतं कर्तुम् इच्छामि अस्माकम् अद्यतन कार्यक्रमस्य ये भवन्ति मुख्यातिथिवैराः डॉक्टर योगेन्द्र महान्तः महाभागाः। तेषां महाभागानां कृतेपि अहं हार्दिकं स्वागतम् अभिवादनं च करोमि। इतः परम् अहं स्वागतं कर्तुम् इच्छामि अस्माकं मध्ये रराजन्ते मान्याः गुरुपादाः डॉक्टर निरञ्जन साहू महाभागाः। येषां चेष्टया एव असाध्य प्रयोगेन एव अस्माकं व्याकरण ज्ञानं नितरामेव प्रवर्धते। तदर्थम् अहं तेषां महाभागानां कृतेपि हार्दिकं स्वागतम् अभिवादनं प्रणामं च व्याहरामि। ततः परं स्वागतं कर्तुम् इच्छामि अस्माकं मध्ये अत्र रसप्रश्नानादाय उपस्थिताः भवन्ति मान्याः डॉक्टर धनञ्जय भञ्ज महाभागाः। अतः तेषां महाभागानां कृतेपि हार्दिकं स्वागतं प्रणामं च व्याहरामि। इतः परं स्वागतं कर्तुम् इच्छामि सारथिकल्पाः ये भवन्ति राष्ट्रीय महासचिववैराः श्रीमन्तः विभूतिनारायणकर महाभागाः। येषाम् एव प्रयत्नेन अस्माकं स्नेहमिलन कार्यक्रमः सुष्ठुतया एव प्रचलन्ति। अतः अहं तेषां महाभागानां कृतेपि हार्दिकं स्वागतं प्रणामं च व्याहरामि। इतः परं स्वागतं कर्तुम् इच्छामि अस्माकं मध्ये अत्र रराजन्ते ये प्रतिभागिनः तेषां सर्वेषां कृतेपि एकतन्त्रेण स्वागतं वितनोमि। इतः परम् अहं स्वागतं कर्तुम् इच्छामि श्रोतारः यदि न भवन्ति तर्हि कार्यक्रमस्य उपयोगिता का, कार्यक्रमस्य सफलता वा का। अतः श्रोतारः अत्र ये खलु ज्येष्ठाः श्रेष्ठाः वरिष्ठाः गरिष्ठाः विद्यन्ते, ये खलु संस्कृतस्य समुपासकाः भवन्ति, विद्वांसः विदुष्यः च अत्र रराजन्ते, तेषां सर्वेषां कृते एकतन्त्रेण अहं स्वागतं करोमि, अभिवादनम् अभिनन्दनं च। अस्तु, इदानीं प्रथमपर्यायं प्रति वयं गच्छामः। प्रथमपर्याये अहम् अत्र संकल्पमन्त्रेण कार्यक्रमस्य शुभारम्भं कर्तुम् आह्वयामि सुश्रीः कादम्बिनी पण्डा महोदयां। कृपया स्वपर्यायं साधयित्वा कार्यक्रमस्य शुभारम्भं विदधतु। ओम नमो नमः। नमो नमः सर्वेभ्यः। अद्यतनकक्षा सर्वेभ्यः हार्दं शुभकामनाः। अधुना वीडियो ऑन करोतु, कृपया वीडियो ऑन करोतु। वीडियो ऑन कृत्वा एव करणीयं। सर्वेषां कृते मम अनुरोधः वर्तते प्रतिभागिनः कृपया वीडियो ऑन कृत्वा एव प्रस्तुतिं ददतु इति। ओम। अधुना संकल्पमन्त्र प्रारम्भः करोमि। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक्
वन्दे संस्कृतमातरम् संस्कृतस्य प्रचाराय नैजं सर्वं त्यजाम्यहम् संस्कृते च सदा भक्तिः वन्दे संस्कृतमातरम् संस्कृतस्य कृते जीवः संस्कृतस्य कृते मनः आत्मनम् आहुतं मन्ये वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम् नमो नमः। भूरिशो धन्यवादः। सम्प्रति संस्कृतगीतपरिवेशनमिति पैरायः विद्यते। अस्तु, अस्मिन् पैराये अत्र गीतगायिकारूपेण अत्र उपस्थिता अस्ति सुश्री पल्लवी पल्लू महोदया। अहम् अनुरोधं करोमि, कृपया स्वपैरायं साधयतु। ओम नमो नमः। सर्वेभ्यो नमो नमः। संस्कृतगीतम् अहं गायामि। अस्मद्देशो भारतवर्षम् अस्मद्देशो भारतवर्षम् भूतललोके शोभितम् भूतललोके शोभितम् अस्मद्देशो भारतवर्षम् अस्मद्देशो भारतवर्षम् भूतललोके शोभितम् भूतललोके शोभितम् कविकुलनन्दित मुनिजनवन्दित कविकुलनन्दित मुनिजनवन्दित सुरलोकसेवित भारतम् सुरलोकसेवित भारतम् शेखर शोभिते हिमगिरिमुकुटम् जलनिधि परिगत पार्श्वम् शेखर शोभिते हिमगिरिमुकुटम् जलनिधि परिगत पार्श्वम् गंगा यमुना कृष्ण कावेरी गंगा यमुना कृष्ण कावेरी प्लावितपूत कलेवरम् प्लावितपूत कलेवरम् अस्मद्देशो भारतवर्षम् अस्मद्देशो भारतवर्षम् भूतललोके शोभितम् भूतललोके शोभितम् आ आ सीतारामवतरितावत्र पावन चलितौ पुंसाम् सीतारामवतरितावत्र पावन चलितौ पुंसाम् गीता ज्ञानं वितरति कृष्णौ गीता ज्ञानं वितरति कृष्णौ युद्धे पार्थं मोहगम् अस्मद्देशो भारतवर्षम् अस्मद्देशो भारतवर्षम् भूतललोके
शोभितम् भूतललोके शोभितम् आ आ योगे तन्त्रे मन्त्रे गणिते विश्वेश्रेष्ठं भारतम् योगे तन्त्रे मन्त्रे गणिते विश्वेश्रेष्ठं भारतम् गीता ज्ञानं वितरति कृष्णो गीता ज्ञानं वितरति कृष्णो युद्धे पार्थं मोहगम् युद्धे पार्थं मोहगम् अस्मद्देशो भारतवर्षम् अस्मद्देशो भारतवर्षम् भूतललोके शोभितम् भूतललोके शोभितम् कविकुलनन्दित मुनिजनवन्दित कविकुलनन्दित मुनिजनवन्दित सुरलोक सेवित भारतम् सुरलोक सेवित भारतम् सुरलोक सेवित भारतम् सुरलोक सेवित भारतम्। धन्यवादः। बहु सुंदरम बहु सुंदरम। बहु उत्तमं बहु शोभनं सत्यमेव अस्मद्देश एव भारतवर्षम् अस्मिन् देशे एव अस्माकं सर्वं भवति अस्मिन् देशे एव पुण्यतीर्थानि सर्वाणि सन्ति अस्माकं देशे किं नास्ति तत्र गङ्गावदेव जलधारा प्रवहति अत्र अस्माकं सर्वत्र एव देवता विराजते अतः अस्माकं देशं भारतवर्षमिति वयं वक्तुं शक्नुमः यत्र ज्ञानस्य आभा विकिरति सर्वत्र एव भवति अतः बहु शोभनं मे अत्र भारतवन्दना इति प्रदीयते तदर्थम् अहं भगिन्याः कृते हार्दिकं धन्यवादं वितनोमि। इदानीम् अस्ति कथाकथनम् इति पैरायः अस्मिन् पैराये अस्माकं मध्ये लघ्वी बालिका एव वर्तते सा अस्ति सुश्रीः सत्याक्षी वाजपेयी अहं तस्याः कृते अनुरोधं करोमि कृपया स्वपैरायं साधयतु। ओम नमो नमः। सर्वेभ्यः नमो नमः। मम नाम सुश्री सत्याक्षी वाजपेयी अहम् अधुना एकां कथां वदामि। कथायाः शीर्षक अस्ति एकः शिरोवस्त्र विक्रेता वनमार्गेण गच्छति स्म। गच्छन् सः श्रान्तः अभवत्। अतः एकस्य वृक्षस्य अधः अस्वपत्। तस्मिन् वृक्षे बहवः चपलाः वानराः वसन्ति स्म। ते अधः आगत्य शिरोवस्त्र विक्रेता स्यूतात् सर्वाः शिरोवस्त्र विक्रेता स्वीकृत्य स्वशिरसि अधारयन्। यदा शिरोवस्त्र विक्रेता प्रबुद्धः अभवत् तदा सः अपश्यत् यत् वानराः तस्य शिरोवस्त्राणि धारयन्ति। सः क्रुद्धः भूत्वा वानरान् वीतवान् परन्तु कोऽपि लाभः न अभवत्। तत् सः एकम् उपायम् अचिन्तयत्। सः स्वशिरसः शिरोवस्त्रं निष्कास्य अक्षिपत्। वानराः तु अनुकरणशीलाः भवन्ति। तस्य अनुकरणं
कुर्वन्तु सर्वे सर्वे वानराः अपि स्वस्वशिरोवस्त्रम् अधः अशितोपन्न शिरोवस्त्रविक्रेता शीघ्रं सर्वाः शिरोवस्त्राणि एकत्र अकरोत् स्वमार्गं च नमो नमः धन्यवाद। धन्यवादः शोभनम् उत्तमः प्रयासः। अस्तु इदानीम् अस्ति समाचारपठनमिति पैरायः। अस्मिन् पैराये प्रवाचिकारूपेण अत्र उपस्थिता अस्ति सुश्रीः सुनीता बेहेरा महोदया। अहम् अनुरोधं करोमि कृपया स्वपैरायं साधयतु। ओम नमो नमः। सुप्रभातम्। रविवासरीयः साप्ताहिकसमाचार भवतां हार्दं हार्दं स्वागतम्। अहमस्मि प्रवाचिका सुश्री सुनीता बेहेरा। इदानीं प्रमुखः वार्ताः विस्तरेण। प्रधानमन्त्री शैशल्य यात्रा। प्रधानमन्त्री नरेन्द्र मोदी त्रिदिवसीय शैशल्य यात्रां ह्यः प्रातः अभवत्। शैशल्य देशस्य स्वर्ण जयन्ती राष्ट्रीय दिवसः समारोहे सः विशिष्ट अतिथिरूपेण उपस्थितः अभवत्। 15/2/2000 वर्षात् अनन्तरं तस्य इदं प्रथमः शैशल्यदेशयात्रा अभवत्। विदेश मन्त्रालयेन सूचितं यत् भारतीय सशस्त्रसेनायाः एकं दलं भारतीय नौसेनायां नौपोतयुगलं च अस्मिन् उत्सवे सहभागम् अकुर्वन्। यात्राकाले प्रधानमन्त्री द्विपक्षीय सहयोगस्य सर्वेषां पक्षाणां समीक्षा कर्तुं परस्परहितस्य क्षेत्रेषु अन्ताराष्ट्रियेषु च विषये सविस्तर विचारणार्थं शैशल्यदेशस्य राष्ट्रपति डॉक्टर पैट्रिक हर्मनी इत्यनेन सह संवादम् अकरोत्। सः भारत टैक्सी केंद्रीय गृहमंत्री अमित शाह यह गुजरात भारत टैक्सी इति सहकारिताधृतः भाटकयान सेवायाः शुभारम्भः अकरोत्। सहकारिता क्षेत्रस्य वरिष्ठाधिकारिणः विभिन्नानां संस्थापनानां प्रतिनिधितः भारत टैक्सी सम्बद्धः 4,000-अधिकः सारथी इति चालकः च अस्मिन् समारम्भे सहभागः अकुर्वन्। आदौ अहमदाबाद, सूरत, वडोदरा इत्यादिषु गुजरातस्य 14 जनपदेषु अस्याः सेवायाः आरम्भः अभवत्। आगामी मासपर्यन्तं राज्ये सर्वत्र सेवा विस्तारस्य योजना अस्ति। सः उपवेशनं गृहमन्त्री अमित शाहः गतमासे मादकद्रव्याणि विरुद्ध संयुक्तसङ्घर्षाय आहूतवान्। सः अवदत् यत् मादकद्रव्याणां प्रकोपः राष्ट्रियसुरक्षैः, सामाजिकस्थिरतायै, आर्थिकहितायः विना देशस्य च भविष्यायः भयं जनयति। सः आध्यात्मिक नेतॄन् यूनः मातृशक्तिं च अस्य संघर्षस्य कृते एकस्मिन् मञ्चे आगत्य कार्यं कर्तुम् आग्रहितवान्। श्री शाह नवदिल्ल्यां मादकद्रव्यविषये संयोजनः केन्द्रस्य 10 शीर्षः स्तरीयसभां संशोधन एवं अभ्यभाषत्। अयोध्या उत्तरप्रदेशः आरक्षितबलेन श्रीरामजन्मभूमि तीर्थक्षेत्र न्यासस्य दानराशि वञ्चना प्रकरणे प्रथम सूचना प्रतिवेदनाधारणे 8 जनाः निगडिताः। इदं तावत् प्राथमिकं प्रतिवेदनं मुख्यमन्त्रिणः योगिनः आदित्यनाथस्य निर्देशेन विशेष निरीक्षण दलस्य अनुसन्धान अनन्तरं पञ्जीकृतम् आसीत्। इदं प्रकरणं श्रीरामजन्मभूमि तीर्थक्षेत्रे न्यासेन प्राप्तवान् उपहाराणां दानानां च वञ्चनाः सम्बद्धारोपाणाः प्रकाशन अनन्तरं सम्मुखम् आगतम्। न्यासस्य अनुरोधेन मुख्यमन्त्रिणा योगिना आदित्यनाथेन एकस्य विशिष्ट निरीक्षण दलस्य संघटनाय आदेशः प्रदत्तः।
न्यासिनः सदस्यस्य कृष्णमोहनस्य लिखित आधारेण श्रीरामजन्मभूमि रक्षिकेन्द्र अयम् अभियोगः प्रस्तुतः। कोलकाता दुर्घटना। कोलकातायाः तारातालः भवनः दुर्घटनायाः हतानां संख्या एधित्वा 16 सञ्जातः। तत्र व्रणितानाम् उपचारः SSKM चिकित्सालये प्रवर्तते। ऋतुः। भारतीय ऋतुविभागेन सूचितं यत् सोमवासरं यावत् दिल्ली, पंजाब, हरियाणा, चंडीगढ़, पूर्वोत्तरप्रदेश, राजस्थान, मध्यप्रदेश, महाराष्ट्र, उत्तराखण्डेषु, लक्षद्वीपस्य कतिपयेषु च क्षेत्रे तडित्पातस्य सम्भावना अस्ति। फीफा पादकन्दुकस्पर्धा। फीफा पादकन्दुकस्पर्धा मालिकायाः फ्रान्सेन अमेरिका देशस्य मैसाचुसेट्स् स्थितः बोस्टन क्रीडाङ्गणे आयोजितः द्वन्द्वे एव नॉर्वे दलः 4-1 इति अंकः अन्तरालेन पराजितः। अस्तु, अधुना अत्रैव समापयामः। पुनरपि आगामिनि रविवासरे नूतना वार्ताः उपादायः आगमिष्यामः। भवतु मङ्गलं भूयात्। धन्यवादः। भूमितो धन्यवादः। नमो नमः। समाचारात् परं इदानीं वयम् आगच्छामः गर्भपैरायं प्रति। वस्तुतः अस्माकं मुख्यातिथि वैराणां यदा भाषणं भवति तदा अस्माकं निमित्तं अत्यन्त प्रमुखं वर्तते। अतः अयं पैरायः यदा आगच्छति तदा वयं सर्वेपि उत्कण्ठिताः भवामः। अस्तु, अद्य अस्माकं मध्ये मुख्यातिथिरूपेण अत्र रराजन्ते मान्याः डॉक्टर योगेन्द्र महान्त महाभागाः पुरी स्थिते श्री जगन्नाथ संस्कृत विश्वविद्यालयस्य तत्र प्राचार्यपदम् अलङ्कुर्वन्तः सन्ति। महाभागाः संस्कृतस्य समुपासकाः भवन्ति, परमविद्वांसः अपि भवन्ति। संस्कृतस्य निमित्तं स्वस्य जीवनस्य योगदानं अत्र अत्यन्तं महाभागानां दरीदृश्यते। तदर्थम् अहं हार्दिकं स्वागतं करोमि मान्याः। इदानीं वयं सर्वेपि उत्कण्ठिताः। कृपया स्ववाण्या अस्मान् प्रमोदयन्तु इति। ओम नमो नमः। सर्वेभ्यो नमः। कृष्णं वन्दे जगद्गुरुं। श्रूयते किम्? आम् मान्याः, श्रूयते। जगन्नाथ स्वामी नयनपथगामी भवतु मे। सर्वेभ्यो नमः। परम सम्माननीयाः सदानंद दीक्षित वर्याः, परम सम्माननीयाः विभूतिरंजन कर महोदयाः, परम सम्माननीयाः मान्यमान्याः निरंजन साहू महोदयाः, सभा संचालिका डॉक्टर सागरिका महोदयाः, लक्ष्मीकांत षडंगी वर्याः, अत्र उपस्थिताः ये सन्ति सर्वेषां कृते एकवारं मम पक्षतः अभिनन्दनं, सर्वेषां स्वागतं। मत्कृते अवसरं कल्पितवद्भ्य षडंगी वर्येभ्य कार्तज्ञं व्याहरामि आदौ। वस्तुतः इतः पूर्वं कदापि एतादृशे कार्यक्रमे अहं सम्मिलित नासं लोकभाषा प्रचार समिते, अतः इदं मम कृते सौभाग्यं वर्तते। अस्तु, अत्र ये कार्यक्रमे समवस्थाः सन्ति, ब्राह्मणाः, गुरवः, श्रेष्ठा ज्येष्ठा ये सन्ति, सर्वान् प्रणम्य यथा आदिष्ट अस्ति, यथा अहम् आदिष्टोऽस्मि ह्यः यत् किमपि संस्कृत विषये किमपि अद्य वक्तव्यमिति, अतः वस्तुतः मम तादृशी योग्यता नास्ति, क्षमां याचे। अस्तु, अहं प्रयत्नं करिष्यामि, किञ्चित् वदिष्यामि।
संस्कृतस्य अभ्यासः कथं भवेत् तदर्थं कश्चन कार्यक्रमः अत्र प्रचलति। उद्देश्यं तत्र लिखितमासीत् संस्कृतसम्भाषणं कथं भविष्यति, केन उपायेन वयं कुर्मः, किं किं वयम् आचरामः, इतोपि तत्र के उपायाः भवितुम् अर्हन्ति एवं किमपि अस्ति। यथा संस्कृतं वयं वदामः तत्र वस्तुतः केचन तत्र दोषाः भवन्ति अथवा शुद्धानि वाक्यानि अपि भवन्ति, परं यदि एकस्य शिशोः विषये चिन्तयामः, शिशोः कार्यकलापं पश्यामः, यथा तस्य आचरणं भवति, जन्मनः पश्चात् साक्षात् सः किं करोति, सर्वे शृणुमः कस्यापि कस्यापि भाषायाः एवं रूपेण अवगमनं भवति, यथा श्रवणं, भाषणं, पठनं, लेखनम् एवं विधाने चत्वारि कौशलानि भवन्ति। यथा प्रारम्भिकपर्याये रुदनकार्ये लिप्तः भवति अथवा किमपि मन्यः ध्वनिः बाधते, यदि किञ्चित् स्थानपरिवर्तनं कुर्वन्ति तर्हि सम्यक् स्यात्। इदानीं सम्यक् श्रूयते किम्? आमां श्रूयते। अस्तु। यथा तदनन्तरं किं भवति, शिशुः भाषणं कुरुते, भाषणमाध्यमेन किं भवति, तस्य कश्चन भाषाकौशलस्य विकासः भवति। आदौ यथा मया उक्तं श्रवणं, तदनन्तरं भाषणं, तदनन्तरं इतस्ततः परिवारेषु अथवा समाजे अथवा गृहे, विविधेषु गृहेषु यदा वयं पश्यामः, ये बालाः वस्तुतः भवन्ति, चिन्तयन्तु अक्षरज्ञानमपि यदा न भवति तस्मिन् समये यत्र कुत्रापि यदि भवन्ति तस्य पुरतः पुस्तकानि, सः किं करोति, यद्यपि न जानाति तद् दृष्ट्वा किमपि किमपि तत्र वदति, तत्र रङ्गं दृष्ट्वा, अक्षरं दृष्ट्वा, चित्रं दृष्ट्वा किमपि वदति। अतः तत् पठितुं प्रयत्नं करोति। तदनन्तरं किं, लेखनम्। एवं कश्चन क्रमः भवति यस्या कस्यापि भाषायाः, अस्माकं संस्कृत भाषायाः अपि तादृशः क्रम अस्माभिः आचरितः। यत्र कुत्रापि विविधेषु विद्यालयेषु, महाविद्यालयेषु वस्तुतः भाषायाः स्वरूपं किम् अस्ति, आदौ लेखनकार्यं भवति। यथा संस्कृतं पठामः, लेख एवं अक्षरज्ञानम् एवं भवति रूपं, तत्र क्रमः भिन्नं भवति। अतः तत्र क्लेशः अनुभूयते। परं लोकभाषा प्रचारसमिति एवं विधाः बहव्यः संस्थाः सन्ति। एतासां संस्थानां माध्यमेन श्रवण, भाषण, पठन, लेखन कौशलं वस्तुतः आचरितम्। अनेन माध्यमेन ऑनलाइन माध्यमेन भवतु अथवा इतोपि भिन्न माध्यमेन भवतु, बहवः कार्यक्रमाः आयोज्यन्ते। यथा रसप्रश्नं, गीतं, समाचारपाठम्, एतत्
एवं विविधः कार्यक्रमः वस्तुतः प्रचलति कश्चन आनन्दस्य विषयः वर्तते संस्कृतशिक्षकाणां कृते इतोपि दायित्वं भिन्नं भवति कीदृशं यत् ये संस्कृतशिक्षकाः भवन्ति ते यदि ये यासु यासु कक्षासु ते पाठयन्ति विविधासु कक्षासु यदि छात्राणां पुरतः छात्रैः सह संस्कृतेन वार्तालापं ते कुर्वन्ति अथवा प्रयत्नं कुर्वन्ति प्रोत्साहनं ददति शिक्षकः तर्हि संस्कृतवातावरणं तत्र एकं निश्चयेन भिन्नं स्वरूपं तत्र दृश्यते यदि तत्र कुंठित जीवनम अथवा कुंठित आचरणम अथवा तादृशी स्थिति संस्कृत शिक्षकाणां यत्र भवति ते प्रयत्नमेव न कुर्वन्ति परं वयं सर्वे उत्साहयुक्ता अतः अत्र एतादृश कार्यक्रमः प्रचलति ये वयं संस्कृत शिक्षकाः अथवा संस्कृत छात्राः अस्माकं जीवनस्य एक संस्कृतं न केवलं काचित् भाषा संस्कृतं तु वस्तुतः जीवनमेव संस्कृतं संस्कृति युक्तं वर्तते अस्माकं तत्र रोमे रोमे कोणे अनुकोणे यत्र तत्र सर्वत्र कुत्रापि संस्कृतमयं वस्तुतः अस्माकं जीवनं भवति अतः वयं संस्कृतं यदा पाठयामः संस्कृतभाषया एव पाठयामः एतादृशी स्थितिः वस्तुतः स्यात् एतादृश कश्चन दृढसङ्कल्पः आवश्यकः एवं प्रोत्साहनं दीयते उत्साहः अपि भवति आदौ अंतः प्रेरणा आवश्यकी प्रेरणा बिना अथवा अभिप्रेरणं बिना वस्तुतः अधिगम अथवा लर्निंग न भविष्यति अतः अस्माकम् अधिगमः अथवा लर्निंग तदानीमेव भविष्यति ततः पूर्वं प्रेरणा आवश्यकी अंतः प्रेरणा चिन्तयन्तु कश्चन घोटकः भवति घोटकस्य तादृशी काचित् आंतरिकी इच्छा नास्ति जलं पातुं परं तस्य मस्तकं वयं धृत्वा बलात् यदि तडागे अथवा जले निमज्जयामः तथापि सः घोटकः जलं न पश्यति अतः तादृशी आंतरिकी इच्छा आंतरिकी प्रेरणा आवश्यकी अतः सा तादृशी प्रेरणा अस्मासु अपि आवश्यकी इदानीं युगं कथं परिवर्तनशीलं भवति वयं जानीमः परिवर्तनशीले संसारे परिवर्तनशीले समये वयमपि किं कुर्मः तादृशं वयम् आचरामः परं संस्कृतम् इतोपि कथम् अस्य प्रचारः प्रसारः भवेत् वस्तुतः प्रचार प्रसारः कथं भविष्यति मत्तः प्रारम्भः भवेत् अहं प्रारम्भं करिष्यामि अहम् आदौ संस्कृतं वदिष्यामि तदनन्तरं अहं संस्कृतेन सम्भाषणं न करोमि परं केवलं वदामि प्रान्तीय भाषया यत् संस्कृतेन वक्तव्यं भवान् संस्कृतं वदतु एवं कुर्वन्तु केवलम् आदेशमाध्यमेन किमपि न भविष्यति परं वयं यदि आचरामः आनंदेन आचरामः विश्वासपूर्वकम् आचरामः उत्साहपूर्वकम् आचरामः वयं वदामः उत्साहपूर्वकं तेन अस्माकं भाषाभ्यासः भवति छात्राः अपि शिक्षकं दृष्ट्वा प्रेरिताः भविष्यन्ति अन्यान् अपि वदिष्यन्ति छात्राः परस्परम् अपि वार्तालापं करिष्यन्ति तदनन्तरं विविधेषु मठेषु मन्दिरेषु तत्र 30 अथवा 20 अथवा 10 तत्र सदस्यान् नीत्वा संभाषण शिबिरादिकं चालयितुं वयं शक्नुमः अनेन सर्वेषाम् उपकारः भविष्यति अस्माकं हिताय भविष्यति संस्कृतस्य इतोपि परिवर्धनं भविष्यति वस्तुतः संस्कृतं तु इदानीं बहु सरलं सरसं सर्वं जातम् आदौ अपि एतादृशी स्थितिः आसीत् परम् इदानीं तु संस्कृतम् अति सरलम् इति जनाः विद्वज्जनाः मान्यमान्याः सर्वे कथयन्ति वयमपि इदानीं यत् अहं वदामि इदं सरलमेव संस्कृतम् अत्र काठिन्यं किमपि नास्ति
परं शास्त्रीयभाषा तत्र काचित् भिन्ना भवति भवतु नाम परम् एतादृश कश्चन प्रयत्न पुनः पुनः एकं तत्र भिन्न विषय भवति यत् प्रकाशनं पत्र संस्कृत पत्राणां भवतु पत्रिकाणां भवतु शोध पत्रिकाणां भवतु तत्र किं प्रकाशन कार्यमपि अपेक्षते अनेन माध्यमेन एकं सामान्यम् उदाहरणम् एकं वदामि इदानीं वस्तुतः शिक्षाशास्त्र विभागे अहं विभागाध्यक्षः अस्मि परम् इदानीम् अहं चिन्तयामि एकमासमपि न अभवत् पत्रिकाः कुत्र कुत्र सन्ति तासां काचित् सूची मया निर्मीयते यत्र कुत्रापि भारते सन्ति तस्य तासां पत्रिकां क्रयणं कथं भविष्यति छात्राणां कृते उपकारः भविष्यति एवं मया चिन्त्यते तर्हि भवतां सम्पर्के यदि एतादृश कश्चन सङ्केतः स्यात् निश्चयेन मां प्रेषयन्तु वस्तुतः यत्र अभिज्ञाः जनाः सन्ति यथा निरञ्जन महोदय यत्र व्याकरणस्य अभ्यासः भविष्यति अहमपि तत्र मम अपि सौभाग्यं वस्तुतः तर्हि अधिकं समयम् अतः अहं न वदामि परम् एतादृश कश्चन कार्यक्रमः प्रचलति इति ज्ञात्वा दृष्ट्वा अत्र सम्मिल्य वस्तुतः आनन्दम् अनुभवामि सर्वानपि एकेन तन्त्रेण प्रणम्य अहं विरमामि विस्तरात् धन्यवादः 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 बहु शोभनं मण्डवैरः भूरिषु धन्यवादः वस्तुतः भवदृशानामेव गुणिज्ञानि जनानां संस्पर्शेन पुनश्च अत्र आगमनात् एव अस्माकं ज्ञानवृद्धिः भवति अस्माकं प्रेरणायाः स्रोतं रूपेण एव अत्र भवताम् आगमनं भवति वयं सर्वेपि धन्यधन्याः एव कृतकृत्याः वस्तुतः एवं प्रकारेण भाषणेन अस्माकं केवलं छात्राणां न अपि तु अस्माकमपि प्रेरणा इति भवति अतः वयं सर्वेपि उपकृताः अतः पुनरपि आगच्छन्तु मन्नवैराः पुनरपि एवं प्रकारेण स्ववाण्या एव अस्मान् प्रेरयन्तु इति कामना वर्तते नमो नमः पुनर्मेलनाय पुनर्दर्शनाय च ओम नमो नमः अस्तु धन्यवादः सम्प्रति अस्माकं व्याकरणाभ्यासपैरायः विद्यते अस्मिन् पैराये वयं जानीमः प्रत्येकस्मिन् रविवासरे अस्माकं मध्ये अस्माकं पूज्यवैराः मान्याः गुरुपाराः डॉक्टर निरञ्जन साहू महाभागाः समासीनाः भवन्ति अतीव यत्नेन एव पाठयन्ति मान्यवैराः आगच्छन्तु वयं सर्वे मिलित्वा एव व्याकरणाभ्यासपैरायां अत्र सम्मिलिताः भवामः अस्मिन् पैराये ज्ञानभण्डाररूपेण अत्र सर्वे विषयाः एव समासीनाः भवन्ति अस्तु पुनरपि वयम् अत्र पठामः नमो नमः मण्डवैराः स्वागतं वर्तते ओम मन्नः म्यूट् अस्ति नमो नमः स्वागतम् अभिनन्दनं सर्वेषां प्रायः सप्तवादनतः कक्षा चलति एव सत्यम् अस्तु इदानीं बहु सम्यक् प्रवचनं वयं श्रुतवन्तः अभ्यासो न हि त्यक्तव्यः अभ्यासो हि परमं बलम् अनभ्यासे विषं विद्या अजीर्णे भोजनं विषम् अतः अभ्यासः करणीयः सत्यं समीचीनम् इदानीम् अस्माकं प्रसङ्गः चलति स्म किं कि द्वन्द्व समासः चार्थे द्वन्द्व इति पूर्वम् अस्माभिः विचारितम् आसीत् गते रविवासरे द्वन्द्व समासस्य किं विधिसूत्रम् चार्थे द्वन्द्व च इति कतिधा भवति चार्थे इति कतिविधः चतुर्विधः किं किम् अन्वाचयः समुच्चयः अन्वाचयः इतरेतर पुनः एकशेष समाहार इति समाहार नास्ति एक समाहार इति
तत्र च इति चतुर्विधः वर्तते। स्पष्टम्? एकवारं अहं पत्रं दर्शयामि, द्रष्टुं शक्नुवन्ति सम्यक्। अभ्यासः करणीयः। अयं समीचीनः विषयः वर्तते, परीक्षायाम् आगच्छति। अवगतम्? अक्षराणां मकारोऽस्मि द्वन्द्व सामासिकस्य इति तत्र गीतायाम् अपि उक्तमस्ति। अस्तु, समुच्चय, अन्वाचय, इतरेतर, पुनः समाहार इति चतुर्धा। गते रविवासरे अस्माकं चर्चा आसीत् एव, अस्मिन् विषये चर्चा न क्रियते। पुनः इतरेतर इत्युक्ते तत्र प्रथमं सूत्रं किं? द्वन्द्वे घी, घी संज्ञकं पदं प्रथमं प्रयोज्यं। स्पष्टं? यथा हरिश्च हरश्च हरिहरौ, तत्र घी संज्ञा का भवति? शेषोभ्य सखी। सखी शब्दं वर्जयित्वा पुनः इकारान्त उकारान्त शब्दाः घी संज्ञकाः भवन्ति। स्पष्टं? पुनः एकं सूत्रम् आसीत्, अजाद्यदन्तम्, अच् आदि अत् अन्तम्, अच् आदि अत् अन्तम्, अस्य पदस्य पूर्व प्रयोगः भवेत्। देखो, द्वंद्व समास में सबसे जानने की चीज है कौन से पद का पूर्व प्रयोग होगा, कौन सा पर प्रयोग होगा। ठीक है? अत्र कथयति अच्, अच् इत्युक्ते यथा ईश कृष्णौ, ईशश्च कृष्णश्च ईश कृष्णौ, तथैव अस्ति उष्ट्राश्च खराश्च तेषां समाहार उष्ट्रखरम्। अवगतम्? पुनः अद्य एकं नूतनं सूत्रं वयम् अत्र द्रक्ष्यामः, तदस्ति किम्? अल्पाच्चतरम्। किम्? एकवारम् उच्चारयन्तु। अल्पाच्चतरम्। अल्पाच्चतरम्। अत्र अस्य सूत्रसङ्ख्या वर्तते तत्र अष्टाध्याय्याः द्वितीय अध्यायस्य द्वितीय पादस्य 34 सूत्रं वर्तते। अल्प अच्छतरम् इति सन्धि विच्छेदः क्रियते, किं भवति? अल्प अच्छतरम्। स्पष्टं? तत्र अल्प अच् भवेत्। अच् इत्युक्ते किं? स्वरः। यथा शिवः, शिव वकारस्य अत्र अल्प अस्ति खलु, अक्षरद्वयं वर्तते, वर्णद्वयं, शिव। पुनः अनन्तरं केशव, जो कम अक्षर वाले होंगे, कम अच् वाले होंगे, उसका पूर्व प्रयोग करेंगे। बताइए, शिव में कितने अच् है? 2। शिव द्वयं वर्तते, परंतु अत्र केशव मध्ये त्रयम् अस्ति। इसलिए कौन से पद का पूर्व प्रयोग करेंगे? शिव। शिव। शिव का करेंगे। देखिए, इसलिए द्वंद्व समास में ध्यान देने की बात है। शिवश्च केशवश्च शिव केशवौ। अत्र कीदृशः द्वन्द्वः? इतरेतरे एकशेष समाहार। अत्र कीदृशः द्वन्द्व समासः? इतरेतर। अवगतम्? शिवश्च केशवश्च शिव केशवौ इति। पुनः अस्ति, पश्यतु, प्लक्ष्यश्च और न्यग्रोधश्च। अत्र वृक्षद्वयं वर्तते, प्लक्ष वृक्षोऽपि अस्ति, न्यग्रद वृक्षोऽपि अस्ति। अत्र प्लक्ष इति अक्षरद्वयम्, अस्य पूर्वप्रयोगाः। अवगतम्? पुनः अस्ति धवश्च खदिरश्च धव खदिरौ। स्पष्टम्? तथैव पुनः एकम् उदाहरणम् आगच्छति एकशेषद्वन्द्व मध्ये। इतरत्र अभवत्, समाहारपि अभवत्। समाहारे किं भवति? सूत्रद्वयं स्मरणीयम्। समाहारे एकवचनं, स तु नपुंसकम्। स्पष्टम्? इदानीम् एकशेषं पश्यतु। यथा पिता मात्रा, सूत्रमस्ति किं? पिता मात्रा, माता च पिता च पितरौ इति एकशेष वर्तते, द्विवचनं। वा माता पितरौ द्वयमपि भवति। ठीक है? यथा अत्र कालिदासेन तत्र रघुवंशे मंगलाचरणे उक्तमस्ति किं? जगतः पितरौ। जगतः पितरौ। उच्चै वदतु, उच्चै। जगतः पितरौ। वन्दे पार्वती परमेश्वरौ। अत्र पितरौ इति एकशेषद्वन्द्वः, पुनः पार्वती परमेश्वरौ इति इतरेतरद्वन्द्वः। अत्र इतरेतरद्वन्द्वः वर्तते। स्पष्टम्?
इतरेतरि ऋते तत्र परवल्लिंगम द्वंद्व तत्पुरुषयः तत्पुरुषौ जो अंतिम पदम यत् अस्ति खलु किं पार्वती परमेश्वरौ तत्र अंतिमे यत् पदं वर्तते तस्यैव विभक्ति वचनौ भवतः अवगतम् पार्वती परमेश्वरौ अत्र एकं सूत्रमस्ति परिभाषा वर्तते किं स्वरूपाणाम् एकशेष एकविभक्तौ स्पष्टं किं स्वरूपाणाम् एकशेष एकविभक्तौ एतदस्ति किमपि सामान्य परिभाषा वर्तते स्वरूपाणाम् इति तावत् तत्र पठनीयं स्वरूपाणाम् एकशेष स्वरूपाणां सत्यं सत्यं समीचीनं धन्यवादः अत्र स्वरूपाणाम् एकशेष एकविभक्तौ साधु स्वरूपाणां समान रूपाणाम् एकशेष इत्युक्ते अत्र किं कथयति यत्र एकशेष प्रकरणं भवति यथा अस्य उदाहरणं वर्तते कि भ्राता च स्वसा च भ्राता स्वसा च तर्हि किं भवति अत्र भ्रातरौ अत्र भ्रातरः स्वसारः एकरूपाः भवन्ति सहोदरौ भवन्ति खलु तदेव दुहिता च पुत्रश्च तर्हि किं भवति पुत्रौ इति अवगतम् शब्द के साथ एवं पुनरपि पश्यतु हंसी च हंसश्च तर्हि किं भवति स्वरूप कहाँ है एवं हंसौ तदनन्तरं पुनरपि एकं वर्तते पश्यतु अत्र पदद्वयं आचार्याः स्वरूपाणाम् एकशेष एकविभक्तौ अत्र तु स्वरूपाः न सन्ति भ्राता पृथक् पदं स्वसा इति पृथक् अस्ति अरे एतेषाम् उदरं तु एकम् अस्ति खलु किं सहोदर न कथ्यते खलु सहोदर कः भवति सहोदर आम् तदेव भवति खलु तदर्थं दुहिता च पुत्रश्च यदा वयं कक्षायां तत्र भाषण अत्र तु तथा अस्ति यदा प्रार्थना सभायां वयं भाषणं कुर्मः तत्र छात्र छात्राश्च सन्ति किं कथयामः छात्राः न कथयामः वयं छात्राः छात्रा द्विवारं कथं कथयामः वा छात्राः तत्र तु छात्राः छात्रस्य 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 इति छात्राः तत्र लघुसिद्धान्तकौमुदी भवता दर्शनीयः कौमुदी दर्शनीया अवगतं तत्र गत्वा पश्यतु एतदस्ति अहं वदामि लघुसिद्धान्तकौमुदीतः तत्र एकम् अस्ति अजन्तपुंलिक प्रकरणे आरंभ में स्वरूपाणाम् एकशेष एकविभक्ति सूत्रस्य वर्णन कर चुके हैं तस्य सूत्रस्य तत्र किञ्चित् कानि उदाहरणानि अत्र प्रस्तूयन्ते अत्र पदानि पदानां स्वरूपं तावत् पृथक् दृश्यते हंसी स्वरूप नहीं भाई आप संस्कृत के ऊपर से क्यों देख रहे हो भ्राता स्वसा तो एक ही उधर से है ना भाई बहन कहते कि नहीं अपन एक ही होते कि नहीं समझ में नहीं इसको यदि एक से करेंगे तो भ्रातर आप कहोगे माता भी अलग है पिता भी अलग है पितरों कैसे हो गया वहां भाई के ऊपर से बहस करते हो देख लो जाके कौन बोल रहे हो बताओ आप व्याकरण खोलो व्याकरण देख के मैं बोल रहा हूँ कहा वदति वो माता च पिता च तदर्थं तु पृथक् सूत्रं विद्यते पितरौ अत्रापि लघु सिद्धान्त कौमुदीं पश्यतु तत्र अस्ति स्वरूपाणाम् एकशेष एकविभक्तौ एकविभक्ति भवति वा न एक विभक्तौ यानि स्वरूपाणि एव दृष्टानि तानि एक एव अस्य उदाहरणं किं भवेत् भवान् एकम् उदाहरणं श्रावयतु रामश्च इति रामौ अथवा रामाः एतत् भवितुं शक्नोति यतोहि तत्र एकस्मिन् एव विभक्तौ समानरूपं तत्र दृश्यते रामश्च परन्तु अत्र किं सूत्रं भवेत् अत्र पृथक् सूत्रं भवितुं शक्नोति किं भविष्यति इति भवान् बोधयतु एक साथ उच्चारित होने वाले जो शब्द हैं उनको भी स्वरूप कहते हैं समझ में आएगी नहीं जैसे कहते हैं अपन भाई बहन माता पिता फिर तो सभी हो जाएंगे एक साथ सभी कौन से आएंगे बताओ आप मैं तो नहीं हो सकते ना इसलिए व्याकरण पहले पढ़े जाके देखे वहां क्योंकि अत्र तादृश कदाचित मम दूरभाषं स्वीकरोतु अहं लिखामि पुनः वयम् आवां चर्चां करिष्यामः अत्र तथा पर्याप्तं लिखतु दूरभाषां वदामि भवान् मम दूरभाषां स्वीकरोतु अनन्तरं वयं चर्चां करिष्यामः अत्र तावान् समयः न लभ्यते अवगतम् अस्तु इत्युक्ते अत्र यथा लिखितम् अस्ति अस्मिन् विषये तु पश्चात् चर्चां कुर्मः
स्पष्टं वा न? अन्य कश्चित् प्रश्नः अस्ति वा अत्र? तथैव पश्यतु, श्वश्रुश्च जब हम बोलते हैं हम ऐसे ही बोलते हैं, ससुर सासू, सास ससुर बोलते कि नहीं? सास ससुर बोलते हैं। सास जब लोक भाषायां वयं तथैव कथयामः, तथैव श्वश्रुश्च श्वशुरश्च श्वशुरौ अपि भवति, श्वश्रु ससुरौ अपि भवति। स्पष्टं? तदेव अत्र वर्तते। कदाचित् तत्र शब्द के साथ उच्चारित होने पर भातृ शब्द शेष रहता है, अत्र तथा लिखितम् अस्ति हिंदी भाषायां, तदपि द्रष्टव्यम्। अस्तु, सम्यक्। पुनः समाहार द्वन्द्वेपि अत्र एकं सूत्रं वर्तते। यथा किं तत्र द्वन्द्वश्च प्राणी तुर्य सेनांगानां, पाणि च पादौ च किं भवति? पाणिपादम्। अत्र कीदृश द्वन्द्वः? समाहार द्वन्द्वः। असमाहार द्वन्द्वः। जो समाहारे इत्युक्ते कथम्? अत्र नपुंसकलिङ्गं। हाँ, समाहारे नपुंसकलिङ्गं, पुनः द्वन्द्व समास नपुंसकलिङ्गं, तत्र एकवचनं। यत्र समाहार भवति अत्र नहीं। यथा वयं कथयामः खलु, पंचानां नदीनां समाहार पंचनदं, पंचानां गंगानां समाहार पंचगंगम। तत्र का समासः? पंचगंगम द्वियमुनं। का समासः? अव्ययभाव समास। अव्ययभाव समासः। सूत्रं किम्? नदीभिश्च। हाँ, नदीवाचक शब्दैः सह संख्या शब्द समस्यते चेत् किं भवति? तत्रापि चायम् इष्यते इत्युक्ते अव्ययभाव समासः भवति। स्पष्टं? यत्र ध्यातव्यम्, अत्र चिन्तनीयम्, यत्र एक नपुंसकं न, तत्र समाहार भवति तत्तु नपुंसकम् एकवचनं। स्पष्टं? यथा पुनः कुत्र समाहार भवति? द्विगु समासे। अवगतं खलु? त्रयाणां भुवनानां समाहार त्रिभुवनं। तत्रापि यत्र समाहार तत्र एकवचनं नपुंसकं, परन्तु अव्ययभावे किं भवति? अनव्ययम् अव्ययं करोति चेत् तत्र अव्ययभावोऽपि भवति। स्पष्टम्? अस्तु, इदानीं तथा समयः अल्पः अस्ति। पुनः यथा पश्यतु, अंगवाचक शिरश्च ग्रीवाश्च अनयोः समाहार शिरोग्रीवम्। अत्र संधि अस्ति। अवगतम्? समास संधि भवति वा संधि मध्ये समासः भवति? संधौ समास वा समासे संधि? समासे संधि। हाँ, समासे नित्या। पुनः रथिका च अश्वारोहाश्च, अतिका अश्वरहम्, पाणि तुर्य सेनांगानां यत्र भवति तत्रापि समाहार द्वन्द्वः भवति। स्पष्टम्? स्पष्टं खलु? तदेव उत्तरं पुनरपि अस्ति। वाक् च त्वक् च किं भवेत्? वाक् त्वचम्, स्रक् च त्वक् च स्रक् च अनयोः समाहार त्वक् स्रजम्। अवगतम्? पुनः छत्रं च उपानत् च अनयोः समाहार छत्रो उपानहम्। इत्युक्ते को अर्थः? छत्र और उपानत्। उपानत् किं भवति? चप्पल। छाता जूता कहते ना अपन, छाता जूता लेके जाओ, छाता और जूता, समझ आ रहे कि नहीं? पर आप बताओ, इदानीं अहम् एकं प्रश्नं करोमि। अत्र किमर्थम् इतरत्र न अभवत्? शिरश्च ग्रीवाश्च अनयोः शिरोग्रीवम्, समाहार इतरेतर पुनः एक शेष। उभयोर् मध्ये सामान्य भेदः कः? कथं ज्ञातुं शक्नुमः? कुत्र समाहार करणीयः, कुत्र इतरेतर करणीयः, कुत्र एक शेष भवेत्? पाणि च पादौ च, अत्र पाणि पादौ वा पाणि पादाः लिखामः चेत् अशुद्धं भवेत् वा? कथं ज्ञातुं शक्नुमः? अत्र तु कुत्रापि लिखितं नास्ति व्याकरणे। कुत्रचित् अस्ति चेत् कश्चित् वदेत् चेत् समीचीनम्। कथं ज्ञातुं शक्नुमः? अत्र कुत्र भवेत्? चिन्तनीयम्। पुनः अस्ति कुत्र केषां पदानां पूर्वप्रयोगः क्रियते? यथा ऋतुनक्षत्राणां समाक्षराणाम् आनुपूर्वेण, अत्र आनुपूर्वेण अस्ति, अपोनु नहीं।
आनुपूर्वेण। अवगतम्? यत्र ऋतु नक्षत्राणां समाक्षराणां यथा अस्ति तथा प्रयोगः करणीयः। इसको उल्ट पाल्ट नहीं कर सकते हैं। अवगतम्? तत्र कथं भवति? ऋतु नक्षत्राणां तथैव प्रयोगः करणीयः। यथा हेमन्त शिशिर वसन्ताः तर्हि किं भवति? ये षड् ऋतवः भवन्ति खलु? स्पष्टं? किं किं कुत्र आरम्भः भवति? ऋतु वसंत, पुनः ग्रीष्म वर्षा शरद हेमंत शिशिर वसंत। इनकी जब समास करेंगे, जैसे अपन वसंत शिशिर नहीं बोल सकते हैं, जैसे क्रम है ऐसे ही बोलना है। स्पष्टम? ऋतु नक्षत्राणाम समाक्षराणाम अनुपूर्वेण। स्पष्टम? यत्र वार्तिकं वर्तते सूत्रं नास्ति। तथैव नक्षत्राणां विषये अपि वर्तते। कृतिका रोहिण्यौ, रोहिणी कृतिके न भविष्यति। पुनः लघु अक्षरं च पूर्वं, यत् लघु अक्षरम् अस्ति तस्य पूर्वप्रयोगः करणीयः। इदानीम् अन्येपि सन्ति, प्रायः समयः सञ्जातः। किं यदि समय अस्ति चेत् एकां प्रहेलिकां श्रावयामि, न चेत् मास्तु। किं भो? वस्तुतः अस्मिन् विषये चर्चा तु बहुला भविष्यति। पुनः आगामि अस्तु, पर्याप्तम्। वस्तुतः समयः अपि सञ्जातः। वस्तुतः समयः केवलं नास्ति। एकां प्रहेलिकां श्रावयित्वा समापयितुं शक्यते मन्यः। अत्र तु केवलं सूचना दीयते, पाठनं न भवति। तत्र एका प्रहेलिका अस्ति, बहु समीचीना प्रहेलिका। प्रहेलिकायां किं भवति? बुद्धेः विकासः भवति। अवगतम्? यथा अस्ति, पश्यतु, कश्चित् पठितुं शक्नोति। त्रैलोक्ये नोपम्ये एतस्य सख्ये किमिति भाससे अनन्तरासानादिर् वा न तृतीयेति मे मतिः। समझ में आए कि नहीं? ना समझाऊं? त्रैलोक्ये इति का समासः? त्रैलोक्यम भवति खलु? त्रयः अवयव लोकाः त्रैलोक्ये। अत्र पश्यतु, तीन लोक में। त्रैलोक्ये इत्युक्ते को अर्थः? त्रैलोक्ये न उपमा एतस्याः, एतस्याः उपमा नास्ति। अवगतम्? हे सखे, तत् किमिति भाससे, वो क्या है? बोलिए, बताइए। वदतु, भवान वदतु। तत् किम? यस्य उपमा वा यस्याः उपमा त्रैलोक्ये नास्ति। अवगतं वा न चेत् हिंदी भाषया वदामि। ठीक है? ऐसी कौन सी पद है जिसके उपमा तीनों लोकों में नहीं है? बोलिए। अब अभी बता रहे हैं क्लू। अनंतरा सा न। अनंतरा मतलब अंतरा इत्युक्ते को अर्थ बीच में। जो तीन अक्षर का एक पद होगा, अक्षर त्रयम भवेत्, इसका जो बीच का अक्षर नहीं है, पुनः आदिर न, पहले वाला भी नहीं होगा। तृतीय इति में मति ही, तृतीय अक्षर होगा। जैसे एक अक्षर कहेंगे कमलम, क नहीं होगा, म भी नहीं होगा, ल होगा। ऐसा एक शब्द बताइए, कौन सा होगा? अवगतम बना? समझ में आ गया होगा? ऐसा कौन सा शब्द है जिसके एक वर्ण का है, जिसकी उपमा संसार में तीनों लोकों में नहीं है? वो कौन सा? मा। साधु, बहुत सम्यक, धन्यवाद, बहुत सम्यक। त्रय अवयवा लोका यस्मिन् तत् त्रिलोकाः शय प्रत्यय भवति चेत् त्रैलोक्यम्, तस्मिन् त्रैलोक्ये। अवगतम्? न उपमा एतस्याः, अत्र वृद्धि संधि। सखे किम इति भाससे कथयति? न अंतरा, अनंतरा सा न आदि, तत्र किम अस्ति? उपमा। शब्द क्या है? शब्द क्या होगा? उपमा। उपन भवति, आदि, आदि भी नहीं है, बीच का भी नहीं है। ये माँ इत्युक्ते को अर्थ? माँ इति को अर्थ? माता। माता। इंदिरा लोकमाता माँ क्षीरब्धि तनया रंभा, अमरकोश कथयति। इंदिरा न इति अर्थे अपि भवति। किम किम? माँ
न इति अर्थे अपि तत्र तदेव कथयामि। मां केवलं न नास्ति, मां मुझको द्वितीय अस्मत् शब्दस्य द्वितीया विभक्ति एकवचने अपि मां मा भवति। तस्य प्रयोगम् अहं श्रावयामि, पश्यतु। मां गच्छ, मां गच्छ इत्युक्ते मत्, मा विद्विषावहै। अत्र मा इति मत्, परन्तु कुत्र अस्ति? असतो मा सद्गमय। अत्र मा इति को अर्थः? मुझको। तमसो मा ज्योतिर्गमय, मृत्युर्मा अमृतं गमय। इत्र मा इति मां, द्वितीया विभक्ति एकवचनम्। अत्र मा इति लक्ष्मी। वदतु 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 रमानी जी, किं वक्तुम् इच्छति? इत्युक्ते मम मुझको के लिए माम इति भवति इति अहम् उक्तवती। इत्युक्ते अत्र अर्थत्रयं भवति। मा इति त्रिधा प्रयुज्यते। एक तो होगा मत, परंतु अत्र मा इति लक्ष्मी, एकं मा भवति यत्र मुझको अस्मत् शब्दस्य द्वितीया विभक्ति एकवचनम्। अहम आवाम वयम मां मा आवाम नो अस्मान् मा। अस्तु, अत्र मा इति लक्ष्मी, उपमा इति शब्द, मा इति लक्ष्मी। माधव, मायाः धव, माधव इति विष्णु इति प्रसिद्धः। अस्तु, अवगतम्? अस्तु, धन्यवादाः। समय प्रदत्तः, श्रुतवन्तः, कृतज्ञोऽस्मि। बहुषु धन्यवादाः गुरुपादाः। वस्तुतः संस्कृतचर्चया एव व्याकरणस्य चर्चा अस्माकं ज्ञानभण्डारस्य उन्मोचनं भवति। तदर्थं वयं सर्वेपि उपकृताः भवामः। अस्तु, अद्य प्रथमवारं अत्र समुपस्थिताः विद्यन्ते। अहं पश्यामि वस्तुतः अत्र विद्वांसः भवन्ति। तत्र आदौ अहम् अत्र नाम नेतुम् इच्छामि। अविनाश महाभागाः अत्र सन्ति। अविनाश वैद्य महाभागाः, मान्याः नमो नमः, प्रणामं निवेदयामि। पुनश्च अत्र डॉक्टर वेद मिश्रा महाभागाः अपि समासीनाः वर्तन्ते। महाभागाः देहली प्रान्ततः एव विद्यन्ते। अस्माकम् अत्र कार्यक्रमे भवतां सर्वेषां स्वागतं विद्यते। नमो नमः। वस्तुतः अस्माकं सौभाग्यम्। एतादृशं वयं यदा प्राप्नुमः तदा वयं सर्वेपि उपकृताः भवामः। अस्तु, धन्यवादः। पुनरपि एवं प्रकारेण आगच्छन्तु। प्रणमामि। सम्प्रति श्लोकावृत्तिः पैरायः विद्यते। अस्मिन् पैराये अत्र श्लोकपाठाय उपस्थिताः भवन्ति मान्याः श्रीमन्तः तत्र सुजीत कुमार महाभागाः। अहं वैष्णवं स्वागतं करोमि मान्याः। ओम नमो नमः। नमो नमः सर्वेभ्यः। अहं श्री सुजीत कुमार सिंह अस्मि। अद्य अहं भवतां समक्षं श्लोक पाठं करोमि। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम् अजोऽपि सन्भयात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वाधिष्ठाय सम्भवामयात्ममायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानं धर्मस्य तदात्मानं सृजाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे जन्म कर्म च मे दिव्यम् एवं यो व्यक्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सो अर्जुन वीतराग भयो क्रोधा मन्मया मामुपाश्रिताः वह वो ज्ञान तपसा पुता मद भाव मां गता। नमो नमः। धन्यवादः। धन्यवादः मान्यः। बहु उत्तमः प्रयासः विद्यते।
एवं प्रकारेण वयं पुनरपि प्रयासं कुर्मः। वस्तुतः सर्वे शक्नुवन्ति इति तथा नास्ति किमपि, परन्तु प्रयासः इति एव प्रमुखं सोपानमिति अहं मन्ये। अतः प्रयासः उत्तमः भवेत् इति एव कामना वर्तते। अस्तु, धन्यवादः, नमो नमः। नमो नमः। सम्प्रति रसप्रश्नः इति पैरायः विद्यते। अस्मिन् पैराये वयं जानीमः सूरततः अत्र संलग्नाः भवन्ति मान्याः डॉक्टर धनञ्जय भञ्ज महाभागाः। अहं सविनयम् अनुरोधं करोमि, कृपया स्वपैरायं साधयन्तु। ओम नमो नमः। ओम नमो नमः। अद्य तु संख्या अधिका, उपस्थिताः सन्ति अनेके, नवीनाः अपि आगताः। तत्र रसप्रश्ने पुस्तकाकारेण मया एकं पुस्तकं प्राप्तं। भवतु, प्रारभ्यते अधुना। आम्, तत्र चंपू इति संस्कृत साहित्ये महत्वम् आदधाति, धारयति। यथा गद्य काव्यं, पद्य काव्यं, तथैव मिश्रित काव्यं चंपू काव्यम् इति कथ्यते। प्रश्नः आगच्छति, संस्कृतस्य प्रथमः चंपू ग्रन्थः कः? विश्वादर्श चंपू, गौरी चंपू अथवा नल चंपू? नल चंपू। आम्। अस्य ग्रंथस्य कर्ता कः? आचार्य भोजराज। न, नल चंपू भोजराज न, त्रिविक्रम भट्टः। आम्। तत्र अद्यावधि नलचंपू कर्ता प्रथमः रचनाकार कर्ता त्रिविक्रमः। धन्यवादः। अद्यावधि रचिताः चंपूग्रन्थाः कति उपलभ्यन्ते? संस्कृत साहित्ये ग्रन्थाः तु चंपूम् आधारीकृत्य मिश्रित ग्रन्थाः कति उपलभ्यन्ते? पाठ्यपुस्तके न सन्ति, तथापि साहित्यिकाः जानन्ति, शास्त्रज्ञाः जानन्ति। अद्यावधि प्रायतः 250 चंपूग्रन्थाः सन्ति। तेषु 75 ग्रन्थाः प्रकाशिताः। अन्ये तु ग्रन्थाः मातृकारूपेण, पाण्डुलिपिरूपेण इतस्ततः उपलभ्यन्ते, परन्तु प्रकाशितानि 75, 25। भवतु, अहम् एकं श्लोकं गायामि। कस्य उपरि एषः श्लोकः? नाटकं स प्रकरणं भाणः प्रहसनं डिमः व्यायोग समवकारो वित्थि अंक इह मृगः 10 इति। एषः श्लोकः कस्य उपरि कथ्यते? दशरूपकस्य। रूपकस्य प्रकारभेदः। भवतु, संस्कृते अति प्राचीनस्य रूपकस्य नाम किम्? अस्मात् प्राक् अहं कथयामि। यथा नाटकं, तत्र शाकुन्तलं, मुद्राराक्षसः इत्यादयः ग्रन्थाः नाटके। प्रकरणे मालतीमाधवं, महोदय। हाँ, कथयन्तु। शारीपुत्र प्रकरणं प्राचीन प्रकरणम् अस्ति वा? आम्, अशोभस निर्मितः ग्रन्थः शारीपुत्र प्रकरणम्। अतीव शोभनम् उत्तरं। शारीपुत्र प्रकरणम् अशोभसेन लिखितं। भवतु, तत्र अभिज्ञान शाकुन्तलस्य उपरि
एषः श्लोकः वैशिष्ट्यं प्रतिपादयति। जानन्ति वा? अभिज्ञानशाकुन्तलं किमर्थं विशेषम्? अस्योपरि अति सरलः अति प्रचलितः श्लोकः विद्यते। जानन्ति वा? कालिदासेन रचितम् अभिज्ञानशाकुन्तलम् अस्य महत्ता वर्णिता श्लोकमाध्यमेन। सः श्लोकः कः? काव्येषु नाटकं रम्य तत्र रम्या शकुन्तला रम्या शकुन्तला तत्रापि च चतुर्थंको तत्र श्लोक चतुष्टयम्। आम्, समीचीनम्। आम्, बाणभट्टस्य कादम्बरी गद्यपुस्तकम् अस्य उपजीव्य ग्रन्थः कः? बृहत्कथायाः। बृहत्कथा। आम्, बृहत्कथा कस्यां भाषायां लिखिता अस्ति? पाली प्राकृतभाषायां। अवधि। अत्र लिखितमस्ति पैशाची भाषा। पैशाची बृहत्कथा पैशाची भाषया लिखिता अस्ति। भवतु कादम्बर्याः अन्तिमभागः उत्तरार्धं कः लिखितवान्? तस्य कनिष्ठपुत्रः पुल्लिनभट्ट। पुलिन्दभट्ट। भूषणभट्ट अथवा भूषणभट्ट। भूषणभट्ट। आम्, भूषणभट्ट। भवतु तत्र नाटके अंक नाम दीयते। प्रथम अंकः, द्वितीय अंकः, तृतीय अंकः। ग्रन्थेषु अध्यायाः भवन्ति। रामायणे काण्ड, महाभारते पर्व, तथैव रूपकेषु आख्यायिका आगच्छति। आख्यायिका ग्रन्थे अध्यायस्य कृते किं नाम? खण्ड, पर्व, निश्वास अथवा आश्वासः? अंकः इति वदन्ति। न, आख्यायिकायां सर्वदा आश्वासः इति भेदत्वेन वर्ण्यते। प्रथमः आश्वासः। अंकः खलु, रूपके अंकः वा? रूपके अंकः। आम्, तर्हि भवती व्याख्यायिका इति उक्तवान्। आम्, आम्, तत्र किं भवति? आख्यायिका आख्यायिका कृते आश्वासः। आश्वासः, निश्वासः, आश्वासः तथैव आश्वासः। भवतु धन्यवादः। अमरकोशस्य कर्ता अमरसिंहः अमरकोशं केन नाम्ना उक्तवान्? नामलिङ्गानुशासनम्। नामलिङ्गानुशासनम् इति अमरकोशस्य वैयाकरणिक नामः। भवतु समीचीनम्। आस्तिकदर्शनं षट्। तत्र सांख्य, योग, न्याय, वैशेषिक, पूर्वमीमांसा, उत्तरमीमांसा इति षट् प्रकार। तथैव नास्तिकदर्शनानि कति? त्रीणि। चार्वाकदर्शन, जैनदर्शन, बौद्धदर्शन। सामान्यतः त्रीणि प्रारंभिक स्तरे, परंतु पर्यायक्रमे नास्तिकदर्शनमपि षट्। जानन्ति वा? जैनदर्शनं, बौद्धदर्शनं, चार्वाकदर्शनम् इति त्रीणि। समीचीनं, दोषः नास्ति। परन्तु परोक्षान्तरे भिन्नरूपेण यदि कथयिष्यामः तत्रापि आस्तिकवत् नास्तिकदर्शने षड्भेदाः भवन्ति। अन्यानि नामानि जानन्ति वा? वस्तुतः बौद्धदर्शनानि तत्र चत्वारः भेदाः। माध्यमिकं, वैभाषिकं, सौत्रात्मिकं, योगाचारं च इत्यनेन चार्वाक जैनयोः मेलनेन षड्विधा। अवगतम्? भवतु। तत्र सप्तर्षयः सन्ति, सर्वे जानन्ति। कश्यपः, त्रि, भरद्वाजः, विश्वामित्र अथ गौतमः इति पंचमुनयः ऋषयः। कश्यप, अत्रि, भरद्वाजः, विश्वामित्रः, गौतमः
अन्यो द्वौ कौ कौ सप्तस्य मध्ये आगच्छतः अन्यो द्वौ अगस्त्यः पुलस्त्यः कुल प्लस्त्य नहीं पुलस्त्य न अगस्त्यः अगस्त्य न मरीचि अस्ति एकः मरीचि न मरीचि अपि न सप्तऋषिषु नास्ति वा कश्यपो अत्रि भरद्वाजः विश्वामित्रोऽथ गौतमः इति पंच ऋषयः प्रथम श्लोकांशे उत्तरार्धे अन्यो द्वौ ऋषौ तत्र याज्ञवल्क्य न गर्ग न गर्ग अपि न अहं श्लोकं गायामि अधुना कश्यप अत्रि भरद्वाजः विश्वामित्रोऽथ गौतमः जमदग्नि वसिष्ठश्च यमदग्नि वसिष्ठ च सप्त एते ऋषयः स्मृताः तत्र वसिष्ठ जमदग्नि इति छात्राः यदि सन्ति लिखन्तु जमदग्नि वसिष्ठः अहं तु ग्रुप् मध्ये पटले श्लोकं स्थापयिष्यामि लोकभाषा प्रचार समिति पटले भवतु तत्र सप्त चिरञ्जीविनः सन्ति अश्वत्थामा तेषु अन्यतमः चिरञ्जीविनः अमरः अस्माकम् आञ्जनेयः श्लोकं गायन्ति वा सम्पूर्णश्लोकं न जानामि किन्तु परशुरामः अस्ति परशुरामः आम् परशुरामोऽपि अस्ति हनुमत् अस्ति अश्वत्थामा अस्ति हाँ यदि कः श्लोकं अश्वत्थामा बलिव्यास आम् हनुमस्य विभीषणः कृपा परशुरामश्च सप्तैते चिरजीविनः समीचीनम् अश्वत्थामा बलिर्व्यासो हनुमश्च विभीषणः कृपः परशुरामश्च सप्तैते चिरजीविनः चिरजीविनः माने अमरत्वं प्राप्तः ओके भवतु तत्र सामान्यतया गृहेषु मन्दिरेषु देवालयेषु पूजाकाले उपचाराः भवन्ति पंच उपचाराः प्रथम तु गन्धः अन्तिमं तु नैवेद्यं मध्ये के उपचाराः आगच्छन्ति पंचसु गन्धः नैवेद्यम् आदौ गन्धः अन्ते च नैवेद्यं मध्ये के आगमिष्यन्ति तत्र श्लोकः विद्यते सम्प्रति न उपलभ्यते तत्र नामानि अहं जानामि गन्धः पुष्पं धूपः दीपः नैवेद्यम् इति पंच उपचाराः अवगतम् गन्धः पुष्पं धूपः दीपः नैवेद्यम् अस्माकं सौभाग्यं यत् एनसीईआरटी मध्ये प्राक्तनः प्रवक्ता स्थाने अध्यापक स्थाने डॉक्टर वेद प्रकाश मिश्रा कार्यरतः आसीत् सम्प्रति सः पूज्य रामदेवस्य भारतीय शिक्षा बोर्ड दिल्ली नगरे सः शिक्षाधिकारी रूपेण स्थानितः अनेकानि पुस्तकानि तेन रचितानि शिक्षा क्षेत्रे संस्कृत साहित्यस्य संवर्धनाय प्रचार प्रसारणाय सः अहर्निशं कार्यं चालयति सः अधुना अस्माकं पटले दृश्यते खलु आम् डॉक्टर वेद इति नाम्ना दृश्यते भवतु स्वागतम् सर्वान् विदुषः प्रणमामि आम् धन्यवादाः अस्माकं कार्यक्रमः पञ्चवर्षेभ्यः प्रति भानुवासरे प्रचलति प्रातः 9:00 सार्धदशवादनपर्यन्तं प्रति सप्ताहे विदुषाः विद्वांसः आगच्छन्ति अतिथिस्थानम् अलङ्कुर्वन्ति स्वस्व मुखोद्घाटनं कृत्वा संस्कृतस्य छात्राणां कृते समसामयिकानां मित्राणां कृते उद्बोधयन्ति भवान् अपि अस्माभिः सह योगसूत्रं स्थापयन्तु मध्यान्तरे आगच्छन्तु अस्माकं संयोजिका प्रत्यक्षरूपेण डॉक्टर सागरिका भट्टाचार्य भगिनी परोक्षरूपेण अस्माकं राष्ट्रीय महासचिव विभूतिनारायण करः तत्र प्राक्तनः प्रधानाध्यापकः महान् वैयाकरणः
डॉक्टर निरंजन साहू महाभागाः अजयमेरु अजमेर स्थानातः अत्र प्रति रविवासरे व्याकरणाभ्यासं चालयन्ति। सर्वे विद्वांसः अत्र एकत्रिताः। एकस्मिन् आकाशे अनेके तारकाः सन्ति। तथैव अस्माकं पटले सार्ध एकहोरापर्यन्तम् अनेके तारकाः उपलभ्यन्ते। आगच्छन्तु सर्वे, अग्रे गमिष्यामः। तत्र पुरुषार्थः चत्वारः, धर्म अर्थ काम मोक्षाः, तथैव चत्वारः आश्रमाः। द्वितीय आश्रमस्य नाम किम्? गृहस्थाश्रमः। गार्हस्थ्य आश्रमः भवतु भवतु। आगमाः सन्ति, आगमग्रन्थाः भवतु। छात्राणां कृते कथयिष्यामि। चत्वारः आश्रमाः ब्रह्मचर्य बाल्यावस्थात् प्रारभ्यते। बटुकजीवनं छात्रजीवनं ब्रह्मचर्यं, ततः सांसारिकजीवनं गार्हस्थ्यं, ततः वानप्रस्थम्, अन्ते च सन्न्यासजीवनं भवतु। अन्यः प्रश्नः आगच्छति, आगमेषु कति प्रकाराः सन्ति? प्रकारत्रयम्। एकः भवति शैवागमः शिवभक्तानां कृते, एकः भवति वैष्णवागमः विष्णुभक्तानां कृते। तृतीय आगमः कः? श्रूयते? शक्ति दुर्गा काली वा भवतु, शाक्त वैष्णव शैव शाक्त। तत्र एक श्लोक विद्यते, गणपति आराध्य पंचदेव नमस्तुते, भिन्ना भिन्न न कर्तव्यो पंचदेव नमस्तुते। तत्र पंचभेदाः सन्ति। नमो तत्र श्लोकस्य प्रथमं मया न नारायणपुत्रे अंबिके भास्करस्तथा भिन्न भिन्न न कर्तव्यं पंचदेव नमस्तुते। तत्र पंचदेवेषु वैष्णव शैव शाक्त इति प्रमुख रूपेण आगम त्रिविधं भवतु भवतु। तत्र याज्ञवल्क्य इति ऋषि आसीत्। तस्य पत्न्याः नाम किम्? कात्यायनी अथवा मैत्रेयी? मैत्रेयी द्वे पत्नी स्तः। मैत्रेयी कात्यायनी पत्नी द्वयं भवद्भिः लक्षितं यत् सर्वदा अहं संख्यात्मक शब्दकाले शब्दस्य उच्चारणकाले द्वयं त्रयं चतुष्टयम् इति संयोजनं कृत्वा कथयामि। किमर्थं पत्नी द्वयं? किमर्थं न पत्न्यौ? सरलं भवति, सहजं भवति, व्याकरणदृष्ट्या संशोधिता भवति। यदि अहं कथयिष्यामि चत्वारः पुत्राः समीचीनं, चतस्रः बालिकाः समीचीनं, चत्वारि मित्राणि समीचीनं, कदाचित् भाषणकाले लिङ्गज्ञानं विस्मर्यते। अतः तत्र बालकत्रयं, बालकचतुष्टयं, बालिकाचतुष्टयं, मित्रचतुष्टयम् इति सर्वत्र समरूपम् इति संख्याशब्दानाम् उच्चारणकाले अन्तिमे पदे अस्मिन् विषये स कथयिष्यति अस्माकं गुरुवरः निरञ्जन साहू महाभागाः अग्रिमे रविवासरे। भवतु। अग्रे अष्टदिशः काः? दशदिशः भवन्ति ऊर्ध्वम् अधः इति, परन्तु मूलतः अष्टदिशः पूर्व पश्चिम दक्षिण उत्तर इति भवति, सर्वे जानन्ति। तो अष्टदिशः कथं भवति? नैऋत्य वायव्य ईशान्य। आग्नेय नैऋत्य वायव्य ईशान्य। आम् आम् भवतु। यदा प्रश्नाः अनेके भवन्ति तदा काठिन्यं भवति। किं पृष्ठ अन्ते आगमिष्यति, समयः सञ्जातः वा? भारतवर्षस्य वैशिष्ट्यम् एकस्मिन् श्लोके दीयते। अति प्रसिद्ध श्लोकः भारतवर्षस्य विषये। प्रथम शब्दः भवति उत्तरं यत्। जानन्ति वा श्लोकः? यस्य हिमालयत् वर्षं तत् भारतं नाम
भारती यत्र सन्तति वर्षम तत् भारतम नाम भारती यत्र सन्तति। अत्र भारती नाम किम? भारत नाम देश, भारती नाम किम? सरस्वती। सरस्वती। अस्माकं सौभाग्यं यत् भारतम् एकमेव राष्ट्रं यत्र सरस्वती वाग्देवी साक्षात् रूपेण अवतीर्णा। सर्वे पंडिताः, सर्वे ज्ञानिनः, सर्वेषां कंठेषु वाग्देवी विराजमाना। अतः वर्षम तत् भारतम नाम, वर्ष नाम देश, वर्ष नाम राष्ट्रम, राष्ट्रम तत् भारतम नाम भारती यत्र सन्तति। अस्य देशस्य प्रथमा प्रथमा पुत्री भवति सरस्वती, सा साक्षात् अवतीर्णा। तया एव वयं सर्वे संस्कृतज्ञाः, वैज्ञानिकाः, यान्त्रिकाः, वैद्याः, चिकित्सकाः, शिक्षकाः अपि अध्यापिकाः अपि भवामः। भवतु। एतानि अन्तिमः प्रश्नः आगच्छति। एतानि पवित्राणि स्थानानि इदानीं भारते न सन्ति। स्टेटमेंट। एतानि पवित्राणि स्थानानि सम्प्रति भारते न सन्ति। अखंड भारत काले, अति प्राचीने भारते एते स्थानानि एतानि भारतस्य अंगभूतानि आसन्। मानसरोवरं सम्प्रति कस्मिन् देशे विद्यते? चीन देशे। मानसरोवर चीन देशे। भवतु। कैलासपर्वतः कुत्र विद्यते? कैलासपर्वतः अपि तत्रैव। तत्रैव नाम चीन देशे। भवतु। शारदा मन्दिरं कुत्र विद्यते? शारदा मन्दिरं पाकिस्ताने। पाकिस्ताने। सिंधु नदी पाकिस्ताने। भवतु। तक्षशिला तक्षशिला पाकिस्तान देशे अस्ति पाकिस्ताने। वर्तमाने। भवतु। तक्षशिलायाः नामकरणं कथं जातं वा जानन्ति? न। तत्र तीर्थङ्करः ऋषभदेवः आसीत् जैनधर्मे। ऋषभदेवस्य पुत्रस्य नाम तक्षः। तेन शिलाखण्डं स्थापितं। तत्रैव तक्षशिला इति प्रसिद्धः विश्वविद्यालयः सञ्जातः। तक्षः ऋषभदेवस्य पुत्रः आसीत्। तेन उद्घाटितं, संस्थापितं, प्रचलितम् इति तक्षशिला। भवतु। पाकिस्ताने। गौरीशङ्कर शिखरं सम्प्रति कुत्र विद्यते? गौरीशङ्कर शिखरं पर्वतं नेपाल देशे। पाशुपतेश्वर कुत्र विद्यते? नेपाल। नेपाल। पाशुपति मन्दिरं काष्ठेन निर्मितं मन्दिरम्, अतीव अद्भुतं मन्दिरं। भवतु। अद्यतनस्य रसप्रश्नः अत्र समाप्यते। समयः सञ्जातः। अग्रे सारयन्तु। अग्रिमे रविवासरे पुनः मिलिष्यामः। तावत् पर्यन्तं सुस्थाः भवन्तु, सर्वे व्यस्ताः भवन्तु। नमो नमः। नमो नमः। धन्यवादः। नमो नमः। धन्यवादः गुरुषु, धन्यवादः। सम्प्रति अत्र मार्गदर्शनमिति पैरायः विद्यते। अस्मिन् पैराये उपस्थिताः वर्तन्ते अस्माकम् अध्यक्षपादाः मान्याः प्रोफेसर् रुणिमा शर्मा महाभागाः। अहं सविनयम् अनुरोधं करोमि, कृपया स्वपैरायं साधयन्तु इति। ओम नमो नमः। नमो नमः। सर्वेभ्यः सर्वाभ्यः च प्रणमाञ्जलिं निवेदयामि। अद्य अतीव शुभनं भवति। अस्माकं स्नेहमेलनकार्यक्रमः बहूनां विद्वज्जनानाम् उपस्थितिः अस्माभिः दृश्यते एव। भवतु नाम समयः सञ्जात एव। अतीव संक्षिप्ततया मम कार्यम् इदानीं करिष्यामि। सर्वादौ अस्माकं गुरुपदानां, सर्वेषाम् अभिभावकस्वरूपाणां मान्यवराणां डॉक्टर सदानन्ददीक्षित महाभागानां कृते श्रद्धापूर्वकं प्रणामं निवेदयामि। अद्यतने स्नेहमेलनकार्यक्रमे मुख्यातिथिरूपेण विराजमानाः सन्ति जगन्नाथसंस्कृतविश्वविद्यालयतः डॉक्टर युगेन्द्र महान्त महाभागाः। महाभागानां कृते कृतज्ञतां निवेदयामि। तथैव अस्मिन् कार्यक्रमे अस्माकं मध्ये प्रति रविवासरवत् अद्यापि विराजमानाः सन्ति
व्याकरणाभ्यासप्रसङ्गे अस्माकं गुरुपदाः मान्याः डॉक्टर निरञ्जनशाह महाभागानां कृते कृतज्ञतां निवेदयामि। रसप्रश्नप्रसङ्गे विराजमानाः सन्ति मान्याः डॉक्टर धनञ्जय भंज महाभागानां कृते श्रद्धापूर्वकं कृतज्ञतां निवेदयामि। अस्माकं ये खलु राष्ट्रीयमहासचिववर्याः विभूतिनारायणकर महाभागानां कृते अपि स्नेहाञ्जलिं निवेदयामि। तथैव अस्माकं या सञ्चालिकाः सर्वेषां प्रियाः मान्याः सागरिका भट्टाचार्याः तासां कृते अपि स्नेहाञ्जलिं निवेदयामि। अन्ये च बहवः विद्वांसः विद्यन्ते तेषां उपस्थितिः अस्माकं कृते गौरवाय भवति। डॉक्टर वेदमिश्र महाभागाः विद्यन्ते, तथैव अविनाश वैद्य महाभागाः विद्यन्ते। तथैव च प्रतिरविवासरे यथैव तिष्ठति तथैव अल्पना गुप्ता महाभागाः विद्यन्ते, प्रतिकृष्णपाणिग्राही महाभागाः विद्यन्ते। एवं प्रकारेण अस्माकं शुभाकाङ्क्षिणः विद्यन्ते। संस्कृतस्य कृते अहर्निशं जागरूकाः ते महाभागाः प्रणम्या एव। तथैव च अस्माकं ये खलु छात्राः विद्यन्ते प्रतिभागिनः विद्यन्ते तेषां कृते अपि स्नेहाञ्जलिं निवेदयामि। सर्वमतीव सुन्दरं भवति, अतीव शुभनमेव भवति। व्याकरणाभ्यासप्रसङ्गे किं कथयामि महाभागै अतीव अस्माकं उपकाराय अतीव सरलतया व्याकरणस्य नियमाः उपस्थापिताः भवन्ति। अतएव तेषां कृते धन्यवादम् एवं सर्वेषां कृते धन्यवादं विज्ञापयामि। ये खलु मुख्यातिथि महाभागाः विद्यन्ते डॉक्टर युगेन्द्र महान्त महाभागानाम् उपस्थितिः अस्माकं कृते आनन्दस्य विषयः। महाभागानां मार्गदर्शनम् अस्माभिः कार्यते। तथैव रसप्रश्नप्रसङ्गे मान्याः डॉक्टर धनञ्जय भंज महाभागाः भारतवर्षस्य स्थाने स्थाने भ्रमणं कृत्वापि गुरुत्वपूर्णकार्येषु निरताः सन्तः अपि अस्माकं कृते प्रतिरविवासरे रसप्रश्नान् आनयन्ति। रसप्रश्नप्रसङ्गे सर्वेषां भागग्रहणमपि प्रशंसनीयं भवति। एवं सर्वेषां कृते धन्यवादं विज्ञापयामि। मत्पक्षतः अधिकं कथनीयं नास्ति एव। सर्वेभ्यः पुनरपि धन्यवादं कृतज्ञतां निवेदयामि। वस्तुतस्तु मम शरीरं सुस्थं नास्ति एव, तथापि येन तेन प्रकारेण संस्कृतस्य कृते एवं प्रकारेण वयं सर्वे एवं प्रकारेण संयुक्ताः स्याम एव। नमो नमः पुनरपि सर्वेभ्यः। जयतु संस्कृतं, जयतु अस्माकं लोकभाषाप्रचारसमितिः, जयतु अस्माकं स्नेहमेलनकार्यक्रमः। नमो नमः पुनरपि सर्वेषां दिनमपि शुभं भवतु। गुरुषु धन्यवादाः मान्याः बहुत्तमं मे मार्गदर्शनमिति पैरायः अस्माकं सर्वेषां कृते अपि अत्यावश्यकः भवति। तदर्थं मे वयं सर्वेपि प्रयत्नशीलाः भवामः एव किं मार्गदर्शनं भवतु इति। अस्तु, धन्यवादः। अधुना अन्तिमः पैरायः विद्यते। अन्तिमे पैराये वस्तुतः शान्तिपाठः इति भवति। शान्तिपाठपैरायं साधयितुम् अत्र अस्माकं मध्ये रराजन्ते अस्माकं सर्वेषामेव प्रिया भगिनी कल्पा इति अस्ति। सुश्रीः प्रियांशी तिवारी महोदया, अहम् अनुरोधं करोमि कृपया शान्तिपाठेन कार्यक्रमस्य सम्पूर्तिं साधयतु इति।
ओम नमो नमः। सर्वेभ्यः सादरं प्रणमामि। अहं प्रियांशी तिवारी अद्य अस्य कार्यक्रमस्य समापनावसरे शान्तिपाठार्थम् उपस्थिता अस्मि। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामया, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। धन्यवादः सर्वेभ्यो। नमो नमः। बहु शोभनं। नमो नमः। पुलिशो धन्यवादः। वयं सर्वेपि अत्र समासीनाः भवामः। वस्तुतः संस्कृतसेवायै एव भवतु अथवा ज्ञानार्जनाय एव भवतु, अस्माकं लक्ष्यं किं भवति? अस्माकं भारतस्य प्रतिष्ठे द्वे, संस्कृतं संस्कृतिस्तथा इति वयं जानीमः। तो अतः एव अस्माकं पुनरुत्थानं भवतु, अस्माकं भारतदेशस्य एव संस्कृतिरक्षणं भवतु, संस्कृतस्य रक्षणमपि भवतु, तदेव अस्माकं प्रचार प्रसारः भवति। अस्तु, वयं सर्वेपि अत्र सम्मिलिताः। पुनरपि आगामिनि रविवासरे वयम् अत्र सम्मिलिताः भविष्यामः। भवतु तावत् शुभमस्तु, शुभं मङ्गलम्। ओम नमो नमः। नमो नमः। नमो नमः। धन्यवादः। नमो नमः। नमो नमः।